श्रीगुरुभ्यो नमः। महाभारतमिदं मोक्षशास्त्रमित्यपि गीयते। अस्मिन् महाभारते ज्ञानदीपेन दीप्तेन पश्यत्यात्मानमात्मनि दृष्ट्वा त्वम् आत्मनात्मानं निरात्मा भव सर्ववित् इति महाभारतस्य सन्देशः वर्तते। यः कश्चन साधकः धर्माचरणं कृत्वा अर्थमपि सम्पाद्य काममपि अनुभूय अस्मिन् लोके प्रवर्तते, जीवनं च जिजीविषति, तस्य अन्तिमं तु लक्ष्यं मोक्षप्राप्तिरेव। अत्र आहारार्थं कर्म कुर्यादनिन्द्यं कुर्यादाहारं प्राणसन्धारणार्थं प्राणासन्धार्याः तत्त्वजिज्ञासनार्थं तत्त्वं जिज्ञास्यं येन भूयो न दुःखम् इति कश्चन श्लोकः वदति। अत्र अस्मिन् लोके अस्मिन् जीवने आहारार्थं आहारप्राप्त्यर्थं अनिन्द्यं कर्म अनिन्दितं कर्म कुर्यात्। आहारप्राप्तिस्तु कुतः? आहारस्वीकारः कुर्याद् आहारं प्राणसन्धारणार्थं, केवलं जीवनार्थमेव आहारस्वीकारः, न तु भोगार्थं। प्राणसन्धारणार्थं कुर्याद् आहारं प्राणसन्धारणार्थं प्राणाः सन्धार्याः। कुत एते प्राणाः सन्धार्याः? जीवनस्य उद्देशः कः? प्राणाः सन्धार्याः तत्त्वजिज्ञासनार्थं, तत्त्वज्ञानार्थमेव अस्य जीवनस्य गतिः भवेत्। तत्त्वं जिज्ञास्यं येन भूयो न दुःखम्। तत्त्वजिज्ञासायाः उपयोगः कः? फलं किम्? येन भूयो न दुःखम्। यत्र किञ्चिदपि दुःखं न भवति, अप्राकृतं स्वरूपसुखमेव भूरि अनुभूयते, तस्याः मुक्तेः प्राप्त्यर्थमेव तत्त्वं जिज्ञास्यम् इति शास्त्रस्य आदेशः वर्तते। बृहदारण्यकादिषु उपनिषत्सु आत्मा वा अरे द्रष्टव्यः श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति साधकं प्रति सन्देशः वर्तते। आत्मा द्रष्टव्यः, अयं जीवात्मा, तदन्तर्गतः परमात्मा अपि द्रष्टव्यः। तदर्थं श्रोतव्यः, प्रथमं परमात्मनः विषयकं समग्रमपि श्रवणं करणीयं, श्रोतव्यः। तदनन्तरं मननं करणीयं भवति, मन्तव्यः, अपि च निदिध्यासितव्यः, मननमपि करणीयम्। एवं सर्वैरपि कर्मभिः आचरितैः आत्मनः दर्शनं भवति, एवं शास्त्रेषु वर्ण्यते। सर्वान् वेदांस्येतिहासान् सपुराणान् सयुक्तिकान् सर्वाण्यपि शास्त्राणि अध्येतव्यानि भवन्ति। सर्वान् वेदांस्येतिहासान् अधीत्य तदनन्तरमेव मननं करणीयम्। तत्र अखिलस्य विज्ञप्तिः सम्यक् ब्रह्मण एव हि। सर्वज्ञः यद्यपि चतुर्मुख ब्रह्मा एव, अन्येषां तु साधकानां तदन्येषां यथायोगम् अखिलज्ञप्तिः उच्यते। योग्यतानुसारं सर्वेपि सर्वज्ञाः भवेयुः इति अनुव्याख्याने आचार्यैः सन्दिष्टमस्ति। यथाशक्ति अखिलान् वेदान् विज्ञाय उपासनं भवेत्। यथाशक्ति कश्चन यदा सर्वाणि शास्त्राणि अधीते तदा प्रथमं परोक्षज्ञानमेव भवति। अस्माकं साधकानां पामराणां प्रथमं शास्त्रजन्यं परोक्षज्ञानमेव भवति। परोक्षज्ञानमपि अस्मिन् जीवनस्य क्रमे नैव दृढः भवति। आदौ अदृढः अस्थिरः एव परोक्षज्ञानविशेषः भवति। तेनैव परोक्षज्ञानेन पुनरपि मननसहितेन ध्यानसहितेन कदाचित् अपरोक्षज्ञानं भवति। कालानन्तरं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते इति यथा गीतायाम् आह गीताचार्यः। बहूनां जन्मनामन्ते ज्ञानवान् भवति, अपरोक्षज्ञानवान् भवति। एतत्तु अपरोक्षज्ञानं
प्रथमं मानसापरोक्षं भवति इति एते क्रमाः, एतानि सोपानानि अस्मिन् साधनक्रमे। प्रथमं तु परोक्षज्ञानं, तदनन्तरं मनोवृत्तिरूपं मनः परिणामरूपम् अपरोक्षज्ञानं, तदनन्तरं स्वरूपापरोक्षज्ञानं, तदनन्तरमेव मुक्तिः इति। अस्मिन् विषये कश्चन श्लोकः महाभारतस्य शान्तिपर्वणि उक्तः वर्तते। ज्ञानदीपेन दीप्तेन केनचन ज्ञानविशेषेण पश्यति आत्मानम् आत्मनि, आत्मनि जीवात्मनि स्वस्य हृदये आत्मानं परमात्मानं यः आततत्वाच्च मातृत्वात् सर्वत्र व्याप्तः सर्वज्ञः सर्वगुणपूर्णश्च इति कारणेन आत्मशब्देन उच्यते, तादृशं परमात्मानं पश्यति। दृष्ट्वा त्वम् आत्मनात्मानं निरात्मा भव सर्ववित्। परमात्मानं आत्मनि जीवात्मनि पश्य, तदनन्तरं निरात्मा भव इति कश्चन सन्देशः। निरात्मा भव इत्यनेन किमयं महाभारतश्लोकः अद्वैतमेव प्रतिपादयति इति कश्चन सन्देहः नूनम् उद्भवेत्। स्वयं साधकः निरात्मा भवति, परमात्मनि च लीनो भवति इति भाति। परन्तु आत्मशब्दस्य अनेके अर्थाः भागवततात्पर्ये तात्पर्यकारैः प्रतिपादिताः अत्र स्मर्तव्याः। सन्देहदेह मनसः बुद्धिजीवाः स्वयं तथा आत्मशब्दोदिताः। अयं देहः, मनः, बुद्धिः अपि च जीवात्मा एवं सर्वेपि आत्मशब्देन प्रतिपादिताः भवन्ति। अत्र निरात्मा इति शब्देन महाभारतस्य शान्तिपर्वणि अस्मिन् श्लोके यः निरात्मा इति शब्दः श्रूयते, निरात्मा इति शब्देन मनसः परित्यागं कुरु इति सन्देशः तत्र प्राप्तव्यः भवति। न तु स्वयं जीवात्मा परमात्मनि लीनो भवेदिति सन्देशः। आत्मशब्दस्य यदा मनः इत्यर्थोऽपि वर्तते तदा मनसः परित्यागं कुरु इति अर्थः। यद्यपि अस्य जडस्य मनसः परित्यागः मोक्षात् प्रागेव भवति, तथापि तत्र अन्यत् किञ्चित् कर्तव्यं वर्तते साधकस्य। यथा इदानीम् आद्यभागे एव प्रतिपादितं, प्रथमं तु शास्त्रस्य परोक्षज्ञानं भवति। परोक्षज्ञानेनैव मननध्यानसहितेन अपरोक्षज्ञानं भवति, किन्तु तद् अपरोक्षज्ञानं नैव स्वरूपापरोक्षं, किन्तु मानसापरोक्षं मनःपरिणामरूपम् अपरोक्षज्ञानमेव भवति। अपरोक्षज्ञानी इति सः अपि साधकः स्तूयते, सः अपि स्वात्मानम् अपरोक्षज्ञानी अस्मि इति भावयति च, परन्तु तादृशम् अपरोक्षज्ञानं केवलं मानसापरोक्षम्। एतत्तु मानसापरोक्षं यद्यपि अपरोक्षज्ञानं, तथापि न पूर्णतः विश्वासयोग्यं भवति इत्येतत् अत्यन्तम् आश्चर्यकरं वर्तते। अस्य विषयः भागवततात्पर्ये आचार्यैः स्पष्टरूपेण समवर्ण्यत। पृथुचक्रवर्तिनः साधनविषये छिन्नान्यधीः अधिगतात्मगतिः निरीहः तत्यत्यजे अच्छिनदिदं वयुनेन तेन। तत् त्यत्यजे मानसापरोक्षं सः तत्याज इति भागवततात्पर्ये श्रूयते। तस्य कश्चन ब्रह्मतर्कश्लोकः भागवतं स्पष्टयति। अपरोक्षतया वृत्तिज्ञानभेदनिरीक्षणं स्वरूपज्ञानसंस्थित्या ज्ञानत्याग उदीर्यते। स्वरूपज्ञानतः सम्यग् गतिर्विष्णुकथासु च। कस्यचन पुरुषस्य यदा मानसापरोक्षज्ञानं भवति, कालानन्तरं यदा स्वरूपापरोक्षज्ञानं भवति, तदा सः स्वरूपापरोक्षज्ञानस्य मानसापरोक्षज्ञानस्य च यः स्पष्टः भेदः वर्तते तं भेदम् अनुभवति। अनुभूय च मानसापरोक्षं त्यजति
एतादृशमेव मानसापरोक्षं तत्याज पृथुः चक्रवर्ती सर्वैरपि साधकैः एतादृशं मानसापरोक्षज्ञानं मनःपरिणामरूपम् अपरोक्षज्ञानं त्यक्तव्यं भवति यत् तत् नैव स्थिरं ध्रुवं विश्वासयोग्यं च मानसापरोक्षज्ञानस्य त्यागः कर्तव्यः इति भागवततात्पर्ये यः आचार्यैः सन्दिष्टः स एव महाभारते निरात्मा भव निर्मनस्को भव इति सूक्ष्मरूपेण अभ्यधायि परन्तु गुप्तरूपेणापि सः वर्तते तत्र एवञ्च निरात्मा भव इत्यस्य यन्मानसापरोक्षमपि सम्पादितं महता यत्नेन महता कालेन तदपि परित्याज्यमेव कालानन्तरं स्वरूपापरोक्षज्ञानार्थमेव प्रयत्नः करणीयः तत्र एकः सन्देशः वर्तते स्वरूपज्ञानतः सम्यक् गतिर्विष्णुकथासु च सर्वेपि वयम् आत्मनः पंडितं मन्यमानाः पंडितं स्वयं धीराः पंडितं मन्यमानाः इति उपनिषत् अस्मान् अपहसति स्वयं धीराः पंडितं मन्यमानाः सेल्फ स्टाइल स्कॉलर्स वी आर आत्मनः पंडितं मन्यमानाः वयं सर्वेपि इदानीं परोक्षज्ञानस्य सोपाने एव स्मः इत्यस्मिन् विषये अस्माभिः जागरूकैः भवितव्यम् अस्मिन् परोक्षज्ञानस्य सोपाने एव एतादृशः दुरहङ्कारः एतादृशश्च दर्पः अस्मान् आक्रामति इदं तु परोक्षज्ञानरूपं सोपानम् उल्लङ्घ्य मानसापरोक्षरूपं सोपानान्तरम् अस्माभिः प्रविष्टव्यं वर्तते तदपि मानसापरोक्षज्ञानं नैव ध्रुवम् मानसापरोक्षज्ञानस्य स्वरूपापरोक्षज्ञानस्य च महान् व्यत्यासः वर्तते सः व्यत्यासः साधकेन नूनं कस्मिंश्चित् काले अनुसन्धेयः यतः तस्य स्वरूपापरोक्षज्ञानस्य एतादृशं महत्त्वं वर्तते स्वरूपज्ञानतः सम्यक् गतिर्विष्णुकथासु च इदानीं भगवतः कथाश्रवणे अस्माकं पंडितं मन्यमानानाम् आसक्तिः वर्तते श्रोतॄणामपि काचन आसक्तिः वर्तते पाठप्रवचनादि कार्यक्रमाः सर्वेपि प्रवर्तन्ते एव सर्वत्रापि परन्तु अस्मिन् सोपाने परोक्षज्ञानरूपे या इयम् आसक्तिः वर्तते तदपेक्षया मानसापरोक्षरूपस्य सोपानस्य प्राप्त्यनन्तरं महती आसक्तिः भवति परन्तु सापि आसक्तिः नैव ध्रुवा नापि अन्तिमा यदा स्वरूपापरोक्षमेव साधकः प्राप्नोति तस्मिन्नेव काले वास्तविकं धर्माचरणं तेन क्रियते वास्तविकी आसक्तिः तेन अनुभूयते तत्रैव सर्वोपि दुरहङ्कारः सर्वेपि दर्पाः सर्वेपि स्मयाः सर्वेपि तिरस्काराः अन्यान् जनान् प्रति कृताः सर्वेपि क्षीयन्ते तस्मिन् काले सम्यक् गतिः विष्णुकथासु च सम्यक् गतिः तस्मिन्नेव काले भवति इदानीं यत् सर्वं वर्तते तदिदं पाठप्रवचनरूपं प्रहसनमेव धर्माचरणरूपं प्रहसनमेव महाभारतमेव कञ्चन महत्त्वपूर्णं सन्देशं ददाति अयं हि लोको मौनस्य अयं मानस्य कीर्तितः इति यदि कश्चन साधकः पंडितं मन्यमानो वा मानमिच्छति तर्हि अयम् अस्मिन्नेव लोके पुनः पुनः जायते पुनः पुनः मरिष्यति च अयं हि लोको मानस्य यः मानमिच्छति मानार्थमेव सर्वाणि कार्याणि करोति सकामकार्याणि करोति सः अस्मिन्नेव लोके पीडाम् अनुभवति सांसारिकं तापम् अनुभवन् पुनरावर्तते जायते मरिष्यति च
असौ मौनस्य कीर्तितः। यदि कश्चन असौ लोकः अप्राकृतः लोकः प्राप्तव्यः वर्तते तर्हि मानस्य अपेक्षां परित्यज्य मौनस्य मननस्य आचरणं करणीयम्। असौ मौनस्य कीर्तितः इति। तदेव अनेकवारं कर्णाटकभाषायाम् अल्लिरुवुदु नम्मने इल्लिरुवुदु सुम्मने इति उच्यते। ये वयं जनाः साधकाः अस्मिन् लोके स्मः, धार्मिकाः इति आत्मनः भावयामश्च, इदम् अयं लोकः, इमानि गृहाणि च न तु अस्मदीयानि। अस्मदीयानि गृहाणि, अस्मदीयाश्च लोकाः तत्रैव वर्तन्ते। ये लोकाः परोक्षज्ञानानन्तरं, मानसापरोक्षज्ञानानन्तरं, स्वरूपापरोक्षज्ञानानन्तरं प्राप्यन्ते, ते एव लोकाः वास्तविकतया अस्मदीयाः। तान्येव गृहाणि अस्मदीयानि। स एव च परमात्मा अस्मदीयः इति। एवं महाभारते यथा साधकः साधनं कुर्यात् पश्यति आत्मानमात्मनि। अन्यश्च कश्चन श्लोकः वर्तते भागवत तात्पर्ये, त्यक्त्वा देहाद्यात्मभावं जीवरूपे हृदि स्थिते दृष्ट्वा आत्मभावं तं चापि हरिपादाब्ज संस्थितं यदा पश्यत्यापरोक्षात् तदा मुक्तिम् उपैत्यसौ इति। सर्वोऽपि साधकः नाहं देहः नाहम् इन्द्रियाणि इति देहात् इन्द्रियेभ्यश्च पृथक् भावम् अनुभवेत् नूनम्। अपि च जीवरूपे हृदि स्थिते जीवरूपे जीवात्मने यदा पश्यत्यापरोक्षात् हरिपादाब्ज संस्थितं हरिपादकमल समीपवर्तिनं स्वात्मानं जीवात्मानं यदा अयं साधकः अपरोक्षतया पश्यति तदा तस्य मुक्तिः इति। तदेव भागवते श्वेताश्वतर उपनिषदि च विद्यते हृदय ग्रन्थिः छिद्यन्ते सर्वसंशयाः सर्वागग्नोत्तमश्लोके क्षीयन्ते च अस्य कर्माणि दृष्ट एव आत्मनि ईश्वरे। आत्मनि जीवात्मनि यदा ईश्वरः दृश्यते साक्षात्क्रियते तदा एव सर्वेपि संशयाः छिद्यन्ते, सर्वाण्यपि कर्माणि भग्नानि भवन्ति इति भागवत तात्पर्यस्य एवं श्वेताश्वतर उपनिषदश्च सन्देशः वर्तते। मग्नस्य हि परे ज्ञाने ततो दुःखतरं नु किम् इति शान्तिपर्वणि महान् सन्देशः कश्चन यः आचार्यैः नैकवारं सर्वमूले उदाह्रियत। परे अज्ञाने महति अज्ञाने मग्नस्य महत् दुःखं भवति, किं तत्र सुखं वर्तते। एवं च दुःखकरम् एतद् अज्ञानं ज्ञानदीपेन नाशयित्वा यत् अयं शान्तिपर्वणः श्लोकः एवं सूचयति। ज्ञानदीपेन दीप्तेन, ज्ञानदीपः कश्चन प्रकाशमानः अज्ञानस्य एवं पापस्य दुःखस्य च परिहारं करोति। तच्च परिहृत्य अन्तरात्मनि ज्ञानस्य प्रकाशं करोति। मग्नस्य हि परे अज्ञानी ततो दुःखतरं नु किम्, महत् दुःखमेतत्। एवं च अज्ञानमेव दुःखं, ज्ञानमेव महत् सुखम्। एवं च सर्वोऽपि साधकः परोक्षज्ञानस्य सोपानं प्रथमम् अधिरुह्य तदनन्तरं मानसापरोक्षरूपं सोपानं प्राप्य अन्तिमरूपेण स्वरूपापरोक्षरूपं सोपानमपि गत्वा अन्ततः मुक्तिरूपं स्थानं प्राप्नुयात् इति महाभारतकर्तुः वेदव्यासस्य सन्देशः वर्तते। निरात्मा भव हे जीव, हे साधक, त्वं निरात्मा भव, मानसापरोक्षस्य परित्यागं कुरु, स्वरूपापरोक्षज्ञानायैव नियतं प्रयत्नशीलो भवेः इति महाभारतस्य कर्तुः व्यासस्य कृष्णस्य च
सन्देशः यतः कृष्णोऽपि तस्मिन् काले तत्र प्रत्यक्षं स्थितः आसीत् यदा भीष्मः सर्वान् धर्मान् उपदिदेश सानुजाय युधिष्ठिराय एवं च वासिष्ठकृष्णस्य यादवकृष्णस्य च अयं ज्ञानविषयकः सन्देशः महाभारते सर्वत्र विशेषतः शान्तिपर्वणि अनुशासनपर्वणि च श्रूयते। वासिष्ठ यादव कृष्णार्पणमस्तु।